अथ श्री कनकधारास्तोत्रम् प्रारभ्यते। अङ्गम् हरे पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणम् तमालम् अङ्गीकृताखिल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधते वदने मुरारेः प्रेमत्रपा प्रणिहिता निगता गतानि मालादृशुर्मधुकरेव महोत्पलेया सा मे श्रियम् दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविभ्रमदान दक्षम् आनन्दहेतुरधिकम् मुरविद्विषोऽपि ईशन्निषेधतु मयि क्षणमेक्षणार्धम् इन्देवरोदर सहोदरमिन्दिरायाः। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनेनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः। बहुवन्तरे मधुजिताश्रितकौस्तुभेया हारावलेव हरिनीलमये विभाते कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः। कालाम्बुदाललितोरसकेटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्ते भद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमता किल यत्प्रभावान् माङ्गल्यभाजिमधुमाथनि मन्मथेन मय्यापते तदिह मन्थरमेक्षणार्धम् मन्दालसञ्चमकरालय कन्यकायाः। दद्यातयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाः। इष्टाविशिष्टमतयोपययादयार्द्रा दृष्टा त्रिवेष्टिपपदम् सुलभम् लभन्ते दृष्टिप्रहिष्टकमलोदर दीप्तिरिष्टाम् पुष्टिम् कृशिष्टि मम पुष्करविष्टिरायाः। गिर्देवतेति गरुडध्वज सुन्दरेते शाकम्भरेति शशिशेखरवल्लभेते सृष्टिस्थिति प्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीय गुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभुवानि सरोरुहाक्षे त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधे सेवकस्य सकलार्थसम्पदा सन्तनोति वचनाङ्गमानसे स्वां मुरारेहृदहेश्वरीं भजे। सरसिजनिलहे सरोजहस्ते धवलत्रांशु गन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्तवे कनककुम्भमुखावसृष्ट स्वरवाहिनी विमलचारुजलप्लुताङ्गीम् प्रातर्नमामि जगतां जननीम् अशेष लोकादिनाथगृहिणीममृताब्धिपुत्रीम्। कमले कमलाक्षवल्लभे तं करुणापूरतरङ्गितैरपाङ्गै अवलोकय माम किञ्चनानाम् प्रथमं पातुमं कृत्रिमं दयायाः। स्तुवन्ति ये स्तुतिभिर्भुविरन्वहं त्रयीमहीं त्रिभुवनमातरं रमाम् गुणाधिका गुरुतर भाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। श्रीभगवत्पादशङ्कर विरचितं कनकधारास्तोत्रं सम्पूर्णम्।